श्रीमद्भागवते महापुराणे चतुर्थस्कन्धे अथ 12ोऽध्यायः। मैत्रेय उवाच ध्रुवम् निवृत्तम् प्रतिबुद्ध्य वैशसाद् अपेतमन्युम् भगवान् धनेश्वरः तत्रागतश्चारणयक्षकिन्नरैः संस्तूयमानोऽभ्यवदत्कृताञ्जलिम्। धनद उवाच भो क्षत्रियदायाद परितुष्टोऽस्मि ते नग यस्त्वम् पितामहादेशात् वैरम् दुस्त्यजमत्यजः न भवानवदीत्यक्षान् न यक्षा भ्रातरम् तव काल एव हि भूतानाम् प्रभुरप्ययभावयोः अहम् त्वम् इत्यभार्तादीः अज्ञानात् पुरुषस्य हि स्वाप्नी वा भात्यदध्यानात् यया बन्धविपर्ययौ तद्गच्छ ध्रुवभद्रम् ते भगवन्तम् अधोक्षजम् सर्वभूतात्मभावेन सर्वभूतात्मविग्रहम् भजस्व भजनीयाङ्घ्रिम् अभवाय भवच्छिदम् युक्तम् विरहितम् शक्त्या गुणमय्यात्ममायया वृणीः कामम् नृपयन्मनोगतम् मत्तस्त्वमौत्तानपदे विशङ्कितः वरम् वरार्होऽम्बुजनाभपादयोः अनन्तरम् त्वाम् वयमङ्गशुश्रुम। मैत्रेय उवाच स राजराजेन वराय चोदितो ध्रुवो महाभागवतो महामतिः हरौ स वव्रे चलिताम् स्मृतिम् यया तरत्ययत्नेन दुरत्ययम् तमः तस्य प्रीतेन मनसा ताम् दत्त्वा जडविडस्ततः पश्यतोऽन्तर्दते सोऽपि स्वपुरम् प्रत्यपद्यत अतायजत यज्ञेशम् क्रतुभिर्भूरि दक्षिणैः द्रव्यक्रिया देवतानाम् कर्म फलप्रदम् सर्वात्मनि अच्युते सर्वे तीव्रौगाम् भक्तिमुद्वहन् ददर्शात्मनि भूतेषु तमेवावस्थितम् विभुम् तमेवम् शीलसम्पन्नम् ब्रह्मण्यम् दीनवत्सलम् गोप्तारम् धर्मसेतूनाम् मेनिरे पितरम् प्रजाः 36 वर्षसाहस्रम् शशासक्षितिमण्डलम् भोगै पुण्यक्षयम् कुर्वन् अभोगैरशुभक्षयम् एवम् बहुसवम् कालम् महात्मा विचलेन्द्रियः त्रिवर्गौपैकम् नीत्वा पुत्रायादान् नृपासनम् मन्यमान इदम् विश्वम् मायारचितमात्मनि अविद्यारचितस्वप्न गन्धर्वनगरोपमम् आत्मस्त्र्यपत्य सुहृदो बलम् रुद्धकोशम् अन्तःपुरम् परिविहार भुवच्चरम्याः भूमण्डलम् जलधिमेकलमाकलय्य कालोपसृष्टम् इति सप्रययौ विशालाम् तस्याम् विशुद्धकरणः शिववार्विगाह्य बद्वासनम् जितमरुन्मनसा कृताक्षः स्थूले ददार भगवत्प्रतिरूपये तद् ध्यायंस्तत् अव्यवहितो व्यसृजत् समादौ भक्तिम् हरौ भगवति प्रवहनजस्रम् आनन्दबाष्पकलया मुहुरर्द्यमानः विक्लिद्यमान हृदयः पुलकाचिताङ्गो नात्मानमस्मरदसाविति मुक्तलिङ्गः स ददर्श विमानाख्यम् नभसोऽवतरद्ध्रुवः विभ्राजयद्दश दिशो राकापतिमिवोदितम् तत्रानुदेव प्रवरौ चतुर्भुजौ श्यामौ किशोरौ अरुणाम्बुजेक्षणौ स्थितौ अवश्चभ्यगताम् सुवाससौ किरीटहाराङ्गतचारुकुण्डलौ विज्ञाय तावुत्तमगाय किङ्करौ अभ्युत्थितः साध्वस विस्मृतः क्रमः न नाम नामानि गृह्णन्मदुद्विषः पार्षत्प्रधानाविति संहताञ्जलिः तम् कृष्णपादाभिनिविष्ट चेतसम् बद्धाञ्जलिम् प्रश्रय नम्रकन्दरम् सुनन्दनन्दौ उपसृत्य सस्मितम् प्रत्यूचतुः पुष्करणाभसम्मतौ सुनन्दनन्दौ ऊचतुः भो राजन् सुभद्रम् ते वाचम् नो वहितः शृणु यः 5 वर्षस्तपसा भवान् देवम् अतितृपत् तस्याखिल जगद्धातुः आवाम् देवस्य शार्ङ्गिनः पार्षदाविह सम्प्राप्तौ नेतुम् त्वाम् भगवत्पदम् सुदुर्जयम् विष्णुपदम् जितम् त्वया यत्सूरयो प्राप्य विचक्षते परम् आतिष्ठ तच्चन्द्रदिवाकरादयो ग्रहक्षताराः पर्यन्ति दक्षिणम् अनास्तितम् ते पितृभिः अन्यैरभ्यङ्ककर्हिचित् आतिष्ठ जगताम् वन्द्यम् तद्विष्णोः परमम् पदम् एतद्विमानप्रवरम् उत्तमश्लोकमौलिना उपस्थापितमायुष्मन् अधिरोढुम् त्वमर्हसि। मैत्रेय उवाच निशम्य वैकुण्ठ नियोज्य मुख्ययोः मधुच्युतम् वाचमुरुक्रमप्रियः कृताभिषेकः कृतनित्यमङ्गलो मुनीन् प्रणम्याशिषमभ्यवादयत्
अमीत्याप्यक्ष्यदिष्ण्याग्र्यम् पार्षदौ अभिवन्द्य च इयेष तत् अधिष्ठातुम् बिभ्रत् रूपम् हिरण्मयम् तदोत्तानपदः पुत्रः ददर्शान्तकमागतम् मृत्योर्मूर्ध्निपदम् तत्त्वा आरुरोहाद्भुतम् गृहम् तदा दुन्दुभयो नेतुः मृदङ्गपनवादयः गन्धर्वमुख्या प्रजगुः पेतुः कुसुमवृश्चयः स च स्वर्लोकमारोक्ष्यन् सुनीतिम् जननीम् ध्रुवः अन्वस्मरतगम् हित्वा दीनाम् यास्ये त्रिविश्चपम् इति व्यवसितम् तस्य व्यवसाय सुरोत्तमौ दर्शयामासतुर्देवीम् पुरो यानेन गच्छतीम् तत्र तत्र प्रशंसद्भिः पतिवैमानिकैसुरैः अवकीर्यमानो ददृशे कुसुमैः क्रमशो ग्रहान् त्रिलोकीम् देवयानेन सोत्तिव्रज्य मुनीनपि प्रस्ताद्यद्रुवगतिः विष्णोः पदमदाप्यगात् यद्भ्राजमानम् स्वरुचैव सर्वतो लोकास्त्रयो ह्यनुविभ्राजन्त एते यन्नाव्रजन् जन्तुषु येननुग्रह व्रजन्ति भद्राणि चरन्ति ये निशम् शान्ताः समदृशः सुद्धाः सर्वभूतानुरञ्जनाः यान्त्यञ्जसा अच्युतपदम् अच्युतः प्रियबान्धवाः इति उत्तानपदः पुत्रः ध्रुवः कृष्णपरायणः अभूत्रयाणाम् लोकानाम् चूडामणिरिवामलः गम्भीरवेगो निमिषम् ज्योतिषाम् चक्रमाहितम् यस्मिन् भ्रमति कौरव्य मेढ्यामिव गवाम् गणः महिमानम् विलोक्यास्य नारदो भगवान् ऋषिः आतोऽध्यम् वितुदन् श्लोकान् सत्रे गायत् प्रचेतसाम् नारद उवाच नूनम् सुनीतेः पतिदेवतायाः तपः प्रभावस्य सुतस्य ताम् गतिम् दृष्ट्वाप्युपायानपि वेदवादिनो नैवाधिगन्तुम् प्रभवन्ति किम् नृपाः यः 5 वर्षो गुरुदारवाक्षरैः भिन्नेन यातो हृदयेन दूयता वनम् मदादेशकरोजितम् प्रभुम् जिगाय तद्भक्तगुणैः पराजितम् यक्षत्रबन्धुर्भुवि तस्यादिरूढम् अण्वारुरुक्षेत् अपि वर्षपूगैः 6 वर्षो यदहोबिरल्पैः प्रसाद्य वैकुण्ठमवाप तत्पदम् मैत्रेय उवाच एतत्ते विहितम् सर्वम् यत्पृष्टोऽहमिह त्वया ध्रुवस्योद्धाम यशसः चरितम् सम्मतम् सताम् धन्यम् यशस्यमायुष्यम् पुण्यम् स्वस्त्ययनम् महत् स्वर्ग्यम् द्रव्यम् सौमनस्यम् प्रशस्यमगमर्शनम् श्रुत्वैतत् श्रद्धया भीक्ष्णम् अच्युतः प्रियचेष्टितम् भवेद्भक्तिर्भगवति यया स्यात् क्लेशसंक्षयः महत्त्वम् इच्छताम् तीर्थम् श्रोतुःशीलादयो गुणाः यत्र तेजस्तदिच्छोनाम् मानो यत्र मनस्विनाम् प्रयतः कीर्तयेत् प्रातः समवायेद्विजन्मनाम् सायम् च पुण्यश्लोकस्य ध्रुवस्य चरितम् महत् पौर्णमास्यांसि नीवाल्याम् 12श्याम् श्रवणेद वा दिनक्षये व्यतीपाते सङ्ग्रमेऽर्कदिनेऽपि वा श्रावयेत् श्रद्ददानानाम् तीर्थपादपदाश्रयः नेच्छंस्तत्रात्मनात्मानम् सन्तुष्ट इति सिद्ध्यति ज्ञानमज्ञाततत्त्वाय यो दद्यात् सत्पदेऽमृतम् कृपालो दीननाथस्य देवास्तस्यानुगृह्णते इदम् मया ते विहितम् कुरुद्वः ध्रुवस्य विख्यात विशुद्ध कर्मणः हित्वार्भकः क्रीडनकानि मातुः गृहम् च विष्णुम् शरणम् यो जगाम इति श्रीमद्भागवते महापुराणे पारमहंस्याम् संहितायाम् 4th स्कन्धे ध्रुवचरितम् नाम 12ोऽध्यायः।